स्वागतम शुभ स्वागतम सर्वेभ्यः संस्कृतम स्वागतम प्रिय छात्राः सप्तम्यां कक्षायां वयम् एकादशं पाठं पठामः। पाठस्य नाम समवायो हि दुर्जयः। अस्मिन् पाठे वयं पठितवन्तः यत् निर्बलाः चटकः काष्ठकूटः मंडूकादयः निर्बलाः मिलित्वा प्रबलं गजं मारितवन्तः। एतत् कथं सिध्यति नाम यत्र संघे शक्तिः भवति तत्र सम्यक् विजयः प्राप्यते इति अस्माभिः ज्ञातम्। मै डियर स्टूडेंट्स, इन द लास्ट क्लास वी हैव कम टू नो दैट इवन दो ए स्पैरो वुडपेकर एंड द फ्रॉग आर वेरी वीक व्हेन दे आर यूनाइटेड दे आर वेरी डिफिकल्ट टू बी डिफीटेड। दे कैन इवन डिफीट द strongest elephant. That's what we were planning. We have learnt this lesson. For your benefit, I will read you once again and we will move to Abhyasa. Pura ekasmin vrikshe eka chataka prativasati smam. कालेन तस्याः संततिः जाता। एकदा कश्चित् प्रमत्तः गजः तस्य वृक्षस्य अधः आगत्य तस्य शाखां शुण्डेन अत्रोटयत्। चटकायाः नीडं भुवि अपतत्। तेन अण्डानि विशीर्णानि। अतः सा चटका व्यलपत्। तस्याः विलापं श्रुत्वा काष्ठकूटः नाम खगः दुःखेन ताम् अपृच्छत्। भद्रे, किमर्थं विलपसि? तदा चटका अवदत्, दुष्टेनेकेन गजेन मम संततिः नाशिता। तस्य गजस्य वधेनैव मम दुःखम् अपसरे। ततः काष्ठकूटः तां वीणारव नाम्न्याः मक्षिकायाः समीपम् अनयत्। तयोः वार्तां श्रुत्वा मक्षिका अवदत्, ममापि मित्रं मंडूकः मेघनादः अस्ति, शीघ्रं तमुपेत्य यथोचितं करिष्यामः। तदानीं तौ मक्षिकया सह गत्वा मेघनादस्य पुरः सर्वं वृत्तांतं न्यवेदयताम्। मेघनादः अवदत्, यथाहं कथयामि तथा कुरुतम्। मक्षिके, प्रथमं त्वं मध्याह्ने तस्य गजस्य कर्णे शब्दं कुरु, येन सः नयने निमील्य स्थास्यति। तदा काष्ठकूटः चञ्च्वा तस्य नयने स्फोटयिष्यति। एवं सः गजः अन्धः भविष्यति। मार्गे महान् गर्तः अस्ति, तस्य अन्तिके अहं स्थास्यामि, शब्दं च करिष्यामि। मम शब्देन तं गर्तं जलाशयं मत्वा सः तस्मिन् गर्ते पतिष्यति मरिष्यति च। अथ तथा कृते सः गजः मध्याह्ने मण्डूकस्य शब्दम् अनुसृत्य महतः गर्तस्य अन्तः पतितः मृतः च। तथा चोक्तं बहूनाम् अप्यसाराणां समवायो हि दुर्जयः। बहूनाम् अप्यसाराणां समवायो हि दुर्जयः इति पाठः। इदानीं किञ्चित् व्याकरणांशान् पश्यामः, तदनन्तरं प्रत्येकस्य वाक्यस्य वाक्यं पठित्वा तत्र व्याकरणांशान् पठामः। इदानीं यः उत्तरं जानाति सः उत्तरं वदेत्। प्लीज आन्सर् वन् हू नोस् द आन्सर्। प्रथमः प्रश्नः, पुरा इत्यस्य विलोमपदं किम्? पुरा मीन्स् वन्स् अपान् ए टैम्। अधुना, वेरी गुड। पुरा इत्यस्य विलोम पदम अधुना। वृक्षः इत्यस्य पर्याय पदम किम्? पीड़ नास्ति। इन द लास्ट क्लास आई एक्सप्लेन्ड यू, छाया नास्ति। छाया मीन्स शेड। वृक्षः, प्लीज नोट डाउन। तरुहु, तरुहु पादपः, तरुहु
पादपः इन क्लास 6th आल्सो वी हैड वन पोएम कॉल्ड वृक्ष आई टोल्ड यू देन द्रुमः वने वने निवसंतो वृक्ष वने वने निवसंतो यस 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 करेक्ट एवं संततिः इत्यस्य पर्यायपदं किम् संततिः पुत्रः अथवा अपत्यम् इति वदामः उत्तमम् गजः इत्यस्य पर्यायपदं नालक जना इदा हा गजः हस्ति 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 करी इत्यपि वदामः अधः इत्यस्य विलोमपदं किम् उपरि उपरि अधः इत्यस्य विलोमपदं उपरि समीचीनम् विलापम् इत्यस्य विलोमपदम् विलापः क्रन्दनं रोदनम् आनन्दः आनन्दः अथवा सन्तोषः दुःखं विलापः इत्यस्य पर्यायपदं दुःखं क्रन्दनं दुःखम् इत्यस्य विलोमपदं सुखं समीचीनं दुःखम् इत्यस्य विलोमपदं सुखम् समीचीनं खगः इत्यस्य पर्यायपदं किम् चटकः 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 अपि खगः पक्षीः पक्षी खगः नाम पक्षी ख इज देयर नो बिग ख खम नाम आकाशः ग नाम गच्छति यः आकाशे गच्छति सः खगः भवति एवम् चटकावदत् अत्र सन्धिच्छेदः कथं भवति चटकावदत् हा उत्तमं चटक अधिकम् अवदत् चटकावदत् ग्रन्थ अधिकम् आलयः ग्रन्थालयः इतिवत् विवेक अधिकम् आनन्दः विवेकानन्दः इतिवत् नेक्स्ट् दुष्टेनैकेन कथं सन्धिच्छेदः दुष्टेन अधिकम् एकेन उत्तमं दुष्टेन अधिकम् एकेन आ प्लस् ए इट् विल् बिकम् ऐ एक प्लस् एकम् एकैकम् राष्ट्र प्लस् एकम् राष्ट्रैकम् गट् इट् लैक् दिस् दिस् इस् काल्ड् वृद्धिसन्धिः मम सन्ततिः अपत्यं नाशितम् तस्य वधे नैव वधः नाम कः अर्थः वधः किल् किल् मारणं हननं मारणं हर हननं समीपम् इत्यस्य विलोमपदं किम् दूरं दूरं सम्यक् प्रिन्स् सम्यक् उक्तवान् समीपम् इत्यस्य विलोमपदं दूरम् वार्ता इत्यस्य पर्यायपदं किम् न समीपं दूरं वार्ता इत्यस्य असमानार्थकपदं वार्ता अवार्ता वार्ता न्यूस् वार्ता इत्यस्य समानार्थकपदं किम् वार्ता सी द कर्सर कैन यू सी द कर्सर वृत्तांतम वार्ता वृत्तांतम अस्तु मक्षिका वदत् कथं सन्धिच्छेदः मक्षिका अधिकम् अवदत् वेरि गुड् सवर्ण दीर्घ सन्धिः पुनः ममापि कथं सन्धिच्छेदः
मम अधिकम अपि उत्तमम् मित्रम् इत्यस्य पर्यायपदं किम् शत्रुः शत्रुः सखः मित्रम् सखा सुहृत् समीचीनम् समीचीनम् मेघः इत्यस्य पर्यायपदं किम् मेघः मेघः मीन्स् क्लौड् प्लीज नोट डाउन जलदह जलम ददाति खलु हि गिव्स द वाटर दैट्स व्हाई जलदह घनः घनश्याम यू माइट हैव हर्ड द नेम फॉर कृष्णा वी कॉल घनश्याम घनः यस सर घनः नाम मेघः नादः नाम कः अर्थः नादः नादः नाम शब्दः स्वरः साउंड एवं शीघ्रम् इत्यस्य विलोमपदं किम् शीघ्रम् मीन्स फास्ट व्हाट इज द ऑपोजिट ऑफ फास्ट शीघ्रम् स्लोली अशीघ्रम् नास्ति शीघ्रम् विलंबेन विलंबः शीघ्रम् विलंबः पुरः इत्यस्य विलोमपदं किम् पुरः फ्रंट बैक अधुना अधुना पुरः अधः अधः पुरः पश्चात् आर पृष्ठतः पुरः फ्रंट पश्चात् अनन्तरं आफ्टरवर्ड्स पुरः पश्चात् वृत्तान्तम् इत्यस्य पर्यायपदम् वार्ता वार्ता वेरी गुड यथाहं संधिच्छेदं कुर्वन्तु यथाहं अधिकम् अहम् उत्तमं यथा अधिकम् अहं यथाहं मध्याह्ने कथं सन्धिच्छेदः करेक्ट मध्या अधिकम् अहने अधिकम् अहे अहना मीन्स डे इन संस्कृत अहः अह मीन्स डे मध्य अहने इन द सेंटर ऑफ द डे दैट इज द आफ्टरनून गॉट इट मध्याह्ने यू माइट हैव हर्ड दिस वर्ड वेरी फ्रीक्वेंटली बट यू डोंट नो द मीनिंग ऑफ मध्याह्न मध्याह्न मीन्स मध्या मीन्स सेंटर अहना मीन्स डे सेंटर ऑफ द डे दैट इज द आफ्टरनून कर्णे कर्णः इत्यस्य पर्यायपदं किम् कर्णः कर्ण मीन्स इयर्स कान कर्णे श्रोत्रम कर्णः नाम श्रोत्रम प्लीज नोट डाउन नयनम इत्यस्य पर्यायपदं किम् ओके नयनम नयनम नेत्रम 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 लोचनम अक्षी निमिलिया मीन्स क्लोज व्हाट इज द ऑपोजिट ऑफ निमिलिया निमिलिया क्लोजिंग ओपनिंग उन्मिलिया निमिलिया उन्मिलिया तृषा इत्यस्य पर्यायपदं किम् तृषा तृषा मीन्स थर्स्ट प्यास
What do we call for Trusha? Atrusha. Pipasa. Trusha itese paryaya padam. Pipasa. Okay. Jalashayaha nama tadagaha. Pond. Jalashayaha means pond, talab. So jalam itese paryaya padam kim? Niram. Yes. Niram. Payaha. Udakam. Jalam. Udakam. Payaha. Toyaha. These are all the synonyms of water. Niram. Jalam. Margaha itese paryaya padam kim? Marga means rasta. Road. On the way. Disha. All of you know Delhi? Yes, is it? Sir. In front of Rashtrapati Bhavan, one road goes. What is the name of that? Marga. Marga, okay. What is the name of the road which goes in front of Rashtrapati Bhavan? Don't know? Where the parade is conducted on 26th January. Which road that is? Don't know? General knowledge, my dear boys. On which road the parade is conducted in Delhi on 26th January? Rajapath. What is the meaning? What is the name? Rajapath. Rajapath. Pathaha nama margaha. Margaha ityasya paryaya margam pathaha. Antike nama samipe ityartaha. Antike ityasya viloma padam kim? Antike ityasya viloma padam. Duram. Duram uttamam. Shabdam ityasya paryaya padam? Shabdam. Just now I told you. Mandukasya namakim? Vadam. Nadaha. Nadaha. Meghanadaha. Samyak. Bahunam nama many. Api asaranam. Asaranam means weak. Samavayaha ityasya artaha kaham? Samavayaha. Together. Unity, sir. Unity. Samskrita kim vadamaha? Samavayaha. भारत की विशेषता क्या है? अनेकता में एकता. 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 समवायः नाम एकत्रीकरणं. गणः. दुर्जयः इत्यस्य विलोम पदम् सुजयः. दु मीन्स बैड, सु मीन्स गुड. ओके. इदानीम् अभ्यासं कुर्मः. अभ्यासस्य आरम्भं कुर्मः. फर्स्ट एट लीस्ट लेट अस स्टार्ट फर्स्ट प्रैक्टिस. प्रश्नानां उत्तराणि एकपदेन लिखताम्. ऐ विल आस्क यू बाय नेम. फर्स्ट क्वेश्चन टू आर्यन मलिक. वृक्षे का प्रतिवसति स्म? वृक्षे वन वर्ड. वृक्षे का प्रतिवसति स्म? चटका. उत्तमम्. अनंतर प्रश्नः कृष्णकुमार झा. वृक्षस्य अधः कः आगतः? गजः. गजः. उत्तमम्. तृतीयः प्रश्नः हेमंत. गजः केन शाकाम् अत्रोटयत्? बाय व्हाट केन? बाय व्हिच? By what the elephant has broken the branch? Trunk. Axe.
ट्रंक यस दैट फॉर ट्रंक व्हाट वी कॉल केना शाकाम अत्रोटयत यस दैट इज द आंसर सर वदतु सर शुंडेना शुंडेना उत्तमम शुंडेना अनंतर प्रश्नः अस्ति अनीश काष्ठकूटः चटकां कस्याः समीपम् अनयत् मक्षिकायाः सो इट इज इन षष्ठी विभक्ति यू शुड आंसर मक्षिकायाः उत्तमम् अर्चना कुमारी मक्षिकायाः मित्रं कः आसीत् अर्चना मक्षिकायाः मित्रं कः आसीत् Who was the friend of the fly? Manduka. Mandukaha, uttamam. Samyak uttaram datam. Punarekavaram, pashyamaha. Vrikshe ka prasiti vasatisma, chataka. Vrikshasya adaha kaha agataha, gajaha. Gajaha kena shakam atrotayat, shundena. Kashtakutaha chatakam kasyaha samipam anayat. मक्षिकायाः मक्षिकायाः मित्रं कः आसीत् मण्डूकः इति सर्वैः शुद्धं उत्तरं दत्तम् अस्ति